देवी सूक्तम्। ॐ श्री गुरुभ्यो नमः। हरि ओम्। सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ। अहं रुद्रेभिर्वसुभिश्चराम् अहमादित्यै रुदविश्वदेवै अहं मित्रावरुणो भाविवर्म्यहमिन्द्राग्नि अहमश्विनो भा अहं सोममाहनसं बिभर्म्यहं त्वष्टारमुदभूषणं भगम् अहं ददामि द्रविणं हविष्मदे सुप्राव्यये यजमानाय सुन्वते। अहं राष्ट्री सङ्गमनी वसूनां चिकितुषी प्रथमा यज्ञियानां तां मां देवा व्यदधु पुरुत्रा भूरिस्तात्रा भूर्यां वेशयन्ति। मया सो अन्नमत्ति यो विपश्यति यः प्राणिति ययीं शृणोत्युक्तम्। अमन्तवो मान्त उपक्षियन्ति श्रुतिश्रुत श्रद्विवन्ते वदामि। अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुदमानुषेभि। यं कामयेतं तमुग्रं कृणोमि तं ब्रह्माणं तं ऋषिं तं सुमेधाम्। अहं रुद्राय धनुरातनोमि ब्रह्मद्विषे सरवे कन्तभावो। अहं जनाय समतं कृणोम्यहं यावा पृथिवी आविवेश। अहं सुवे पितरमस्य मूर्धन्मम योनिरस्व अन्तः समुद्रे। ततो विदिष्टे भुवनानु विश्वो तामुं त्यां वर्ष्मणो वस्पृशामि। अहमेव वात इव प्रभां यारभमाना भुवनानि विश्वा परोति वा परयेण पृथिव्यै तावती महिना सम्बभूव। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु।